श्रीप्रह्लादेन कृतम् श्रीनृसिंहकवचम् नृसिंहकवचम् वक्ष्ये प्रह्लादे नोदितम् पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करम् चैव स्वर्गमोक्षप्रदायकम् ध्यात्वा नृसिंहम् देवेशम् हेमसिंहासनस्थितम् विहृतास्यम् शरदिन्दु शरदिन्दुसमप्रभम् लक्ष्म्यालिङ्गित वामाङ्गम् विभूतिभिरुपासितम् चतुर्भुजम् कोमलाङ्गम् स्वर्णकुण्डलशोभितम् रत्नकेयूरमुत्रितं रत्नकेयूरमुद्रितम् पीतनिर्मलवाससं सङ्काशम् वाससम् इन्द्रादिसुरमौलिस्थ स्फुरन् माणिक्यदीप्तिभिः विराजितपदद्वन्द्वम् शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानम् मुदान्वितम् स्वहृत्कमलसंवासम् कृत्वा तु कवचम् पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः

प्रसिम्हो रसनाम मम वक्त्रम् पाद त्रिंदुवदन है सता प्रश्लाद वंदित है प्रसिम्हफ पादु में कंठम स्कंधोभु भरणां दक्रते भुज है प्रसिम्हफ पादु में भुजो करो में देववरदो प्रसिम्हफ पादु सर्वत है प्रदयम् निवासम पा हरी मध्यम पाण्य क्षुक्षिदारण ना मे पाहरी स्वनाब्रह्म संस्तु ब्रह्मांडकोट कट्या यु कटि गुह्यं मे पा गुह्या गुह्यूपृक् मनोभव पा चुनी नरूपत जंघे पाधरा अर्था सौ नृकेसरी सुरराज्य प्रतः पात पाद मे गृह सहस्रशीर्षा पूछ पा सर्वशस्तनु महोग्र पूर्वत पा महवीराग्रजो गिता महाविष्णुर्दक्षिणे तो महाज्वालस्तु नईतौ पश्चिम पाशो दिशि मुख है नृसी पा वायव्यां भूषण विग्रह ईशान्या पा भद्रो मे सर्वंगलदायक संसार पा मृत्योर्मृत्युर्नृकेसरी इदम् नृसिंहकवचम् प्रह्लादमुखमण्डितम् भक्तिमान्यः पठेन् नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यम् यम् कामयते कामम् तम् तम् प्राप्नोत्य संशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी विजयीभवेत् भूम्यन्तरिक्षदिव्यानाम् ग्रहाणाम् विनिवारणम् वृश्चिकोरगसम्भूत विशापहरणम् परम् ब्रह्म राक्षसयक्षाणाम् दूरोत्सारणकारणम् भूर्जे वा तालपत्रे वा कवचम् लिखितम् शुभम् करमूले धृतम् येन सिद्ध्येयुः कर्म सिद्धयः देवासुरमनुष्येषु स्वम् स्वमेव जयम् लभेत् एकसन्ध्यम् त्रिसन्ध्यम् वा यः पठे नियतो नरः सर्वमङ्गलमाङ्गल्यम् भुक्तिम् मुक्तिम् च विन्दति द्वात्रिंशतिसहस्राणि पठे शुद्धात्मनां नाम कवचस्यस्य मंत्रस्य मंत्रसिद्धिः प्रजायते अनेन मंत्रराजेन कृत्वा भस्माभिमंत्रणम् तिलकं विज्ञसेद्यस्तु तस्य गृहभयं हरेत त्रिवारं जवमानस्तु दत्तं वार्यभिमंत्र्यच प्राशयेद्यो न रो मन्त्रम् नृसिंहध्यानमाचरन् तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत् मनसा चिन्तितम् यत्तु स